Ram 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 Sarvebhyah. Welcome to the class 24 of Bhagavata Bhava. Gurureva gatirgurumev bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh matirasti gurau mama pahi gurom जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. We shall begin with the 15th verse today. त्वन्नित्यमुक्त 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 परिशुद्ध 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 विबुद्ध आत्मा विबुद्ध आत्मा विबुद्ध आत्मा कूटस्थः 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 आदिपुरुषः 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 भगवान् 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 त्र्यधीशः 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 यद्बुद्ध्यवस्थितिम् यद्बुद्ध्यवस्थितिम् अखण्डितया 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 स्वदृष्ट्या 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 द्रष्टास्थितौ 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 अधिमखः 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 व्यतिरिक्त आस्से व्यतिरिक्त आस्से व्यतिरिक्त आस्से त्वन्नित्यमुक्त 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 परिशुद्ध विबुद्ध आत्मा परिशुद्ध विबुद्ध आत्मा परिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषः कूटस्थ आदिपुरुषः कूटस्थ आदिपुरुषः भगवांस्त्र्यधीशः भगवांस्त्यधीशः भगवांस्त्यधीशः भगवांस्त्र्यधीशः. That anuswara becomes like makara. भगवांस्त्र्यधीशः भगवांस्त्यधीशः भगवांस्त्यधीशः यद्बुद्ध्यवस्थितिम् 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 अखण्डितया स्वदृष्ट्या अखण्डितया स्वदृष्ट्या अखण्डितया स्वदृष्ट्या द्रष्टास्थितावधिमखः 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 व्यतिरिक्त आस्से व्यतिरिक्त आस्से व्यतिरिक्त आस्से त्वन्नित्यमुक्त परिशुद्ध विबुद्ध आत्मा त्वन्नित्यमुक्त परिशुद्ध विबुद्ध आत्मा त्वन्नित्यमुक्त परिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः कूटस्थ आदिपुरुषो भगवंस्त्र्यधीशः कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः
कूटस्थ आदिपुरुषो भगवान् स्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टास्थितावधिमखो व्यतिरिक्त आस्ते द्रष्टा स्थितावधिमुखो व्यतिरिक्त आस्ये अधिमखो not मुखो द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये त्वन्नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान् स्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ये यस्मिन् विरुद्धगतयः विरुद्धगतयः ह्यनिशं पतन्ति विद्यादयः विविधशक्तयः विविधशक्तयः आनुपूर्व्यात् आनुपूर्व्यात् तद्ब्रह्म तद्ब्रह्म विश्वभवम् विश्वभवम् एकमनन्तम् एकमनन्तम् आद्यम् आद्यम् आनन्दमात्रम् आनन्दमात्रम् अविकारम् अविकारम् अहं प्रपद्ये यस्मिन् विरुद्धगतयः ह्यनिशं पतन्ति विद्यादयो विविधशक्तयः आनुपूर्व्यात् तद्ब्रह्म विश्वभवम् एकमनन्तमाद्यम् आनन्दमात्रम् अविकारमहं प्रपद्ये यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात्
विद्यादयो विविधशक्तयानुपूर्व्यात् विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये आनन्दमात्रमविकारमहं प्रपद्ये आनन्दमात्रमविकारमहं प्रपद्ये यस्मिन् विरुद्धगतयो यनिशं पतन्ति विद्यादयो विविधशक्तयानुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषः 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 हि भगवन् हि भगवन् हि भगवन् तव पादपद्मं तव पादपद्मं तव पादपद्मम् आशीस्तथा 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 अनुभजतः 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 पुरुषार्थमूर्तेः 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 अप्येवमार्य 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 भगवान् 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 परिपाति दीनान् परिपाति दीनान् परिपाति दीनान् वाश्रेव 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 वत्सकम् वत्सकं वत्सकम् अनुग्रह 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 कातरोऽस्मान् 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 सत्याशिषो हि भगवन् सत्याशिषो हि भगवन् सत्याशिषो हि भगवन् भगवंस्तव पादपद्मम् भगवंस्तव पादपद्मम् भगवंस्तव पादपद्मम् आशीस्तथानुभजतः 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 पुरुषार्थमूर्तेः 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 अप्येवमार्य भगवान् अप्येवमार्य भगवान् अप्येवमार्य भगवान् परिपाति दीनान् परिपाति दीनान् परिपाति दीनान् वाश्रेव वत्सकम् वाश्रेव वत्सकम् वाश्रेव वत्सकम् अनुग्रहकातरोऽस्मान् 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 सत्याशिषो हि भगवंस्तव पादपद्मम् सत्याशिषो हि भगवंस्तव पादपद्मम् सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः आशीस्तथानुभजतः पुरुषार्थमूर्तेः
आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमार्य भगवान् परिपाति दीनान् अप्येवमार्य भगवान् परिपाति दीनान् अप्येवमार्य भगवान् परिपाति दीनान् वाश्रेववत्सकमनुग्रहकातरोऽस्मान् वाश्रेववत्सकमनुग्रहकातरोऽस्मान् सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमार्य भगवान् परिपाति दीनान् वाश्रेववत्सकमनुग्रहकातरोऽस्मान्. Good. In this verse, in the third line, there is a Patha Bheda. Many books, especially the Gita Press book, might have Apyeva Marya Bhagavan. That is also correct. The print, there is not a printing mistake. That is a different Patha. But here, since we are following the Sridhariya Tika, so I have stuck to this Patha. That Patha is also fine. So Apyeva Marya Bhagavan. That's how that this thing would be. In upper script, we will stick to it like this. Apyeva Marya Bhagavan. Now today, that is the end of the Dhruvastuti. Today's 3 verses, Samhita, you can recite. त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवान् स्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टास्थितावधिमखो व्यतिरिक्त आस्ये यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्येवमार्य भगवान् परिपाति दीनान् वाश्रेववत्सकमनुग्रहकातरोऽस्मान्.